स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं ततो जायते सर्वं जगदं त्वयि प्रत्यक्षे त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सर्वं गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारपरतरः अर्धे तुलसितं तारेण रुद्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च अन्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणगणिः निश्रद्गायत्री छन्दः श्रीमन्महागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुरहस्तं पाशमुङ्कुशधारिणं वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुभूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायत्यो नित्यं स योगी योगिनां वरः ओम नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते सुलंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्री वरवरदमूर्तये नमः एतदर्वशीषयोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नेन बाधिते स सर्वतस्तुकमेतते स पञ्चमहापापात् समुच्यते सायमदीयानो दिवसकृतं पापं नाशयति प्रातरदीयानो रात्रिकृतं पापं नाशयति सायं प्रातःप्रयुञ्जानो पापो भवति सर्वत्रादीयानो विघ्नो भूति धर्मार्थकाममोक्षं च विन्दति इदमतर्वशीषमिशिषाय नदीयं यो यदि मोहात्तास्यति स पापीयान् भवति सहस्रावर्तनाद्धीयन् काममधीते सन्तमनेन साधयेत् अनेन गणपतिमवशिञ्चति ह्यवाग्मीत् भवति चतुर्थ्यामनुष्णं जपति इत्यतर्वणवाक्यं ब्रह्माद्यावरणं विद्यामवेत्ति कदाचिनीति यो दूर्वाङ्कुरे रजति स वै श्रवणोपमो भवति यो लार्जयति स वै श्रवणोपमो भवति यो लार्जयति सैषोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण युजति स वाञ्छितफलमप्नोति यस्य राज्यसमिद्भिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यान् प्रतिमासन्निधौ वा जत्वा सिद्धमन्त्रो भवति महाविद्यात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषत् ॐ भद्रं कर्णे विष्णुयामदेवाः भद्रं पक्षे माक्षभिर्जत्राः स्त्रीरङ्गैस्तुष्टुवागुं सस्तनोभिः विषेम देवहितैदायुः स्वस्य न इन्द्रो वृद्धश्रवाः स्वस्य न पूषा विश्ववेदाः स्वस्य न सार्क्ष्यो अरिष्णेमिः स्वस्य नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः।